अथ श्री व्यासकृतं पितृस्तोत्रम्। जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरे प्रीतिमापन्ने प्रियन्ते सर्वदेवतः। पिता यस्य क्वचित् दृष्टो न तस्य कश्चित् गतिः। जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः। पृथैव तस्य सर्वाणि कर्माण्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुत्तापः पितुस्तीव्रं विषं दहति यं सुताम्। जपादिविफलं तत्र दग्धश्रुतयुक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननो मतोऽप्येवं कुर्वन्नेवावसेदते। यत्नात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सताम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः। सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधस्तैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौते पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीते करो नित्यं सर्वकर्माणि यथार्हते। जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः।
पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरे प्रीतिमापन्ने प्रियन्ते सर्वदेवतः पिता यस्य क्वचित् दृष्टो न तस्य कश्चित् गतिः जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः पृथैव तस्य सर्वाणि कर्माण्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुत्तापः पितुस्तीव्रं विषं दहति यं सुतां जपादिविफलं तत्र दग्धसृत् युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननो मतोऽप्येवं कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सताम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधस्तैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौते पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीते करो नित्यं सर्वकर्माणि यथार्हते जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरे प्रीतिमापन्ने
प्रीयन्ते सर्वदेवतः पिता यस्य क्वचित् दृष्टो न तस्य कश्चिद् गतिः जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः पृथैव तस्य सर्वाणि कर्माण्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुत्तापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र दग्धसृत्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननो मतोऽप्येवं कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सताम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधस्तैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौते पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीते करो नित्यं सर्वकर्माणि यथार्हते जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरे प्रीतिमापन्ने प्रीयन्ते सर्वदेवतः पिता यस्य क्वचित् दृष्टो न तस्य कश्चिद् गतिः जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः पृथैव तस्य सर्वाणि कर्माण्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुत्तापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र
दग्धसृत्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननो मतोऽप्येवम् कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सताम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधस्तैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौते पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीते करो नित्यं सर्वकर्माणि यथार्हते जाबालेरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरे प्रीतिमापन्ने प्रियन्ते सर्वदेवतः पिता यस्य क्वचित् दृष्टो न तस्य कश्चित् गतिः जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः पृथैव तस्य सर्वाणि कर्माण्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुत्तापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र दग्धसृत्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननो मतोऽप्येवम् कुर्वन्नेवावसेदते यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं
नाभिपद्मोद्भवो येन तुष्टावपितरं सताम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरुवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधस्तैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौते पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीते करो नित्यं सर्वकर्माणि यथार्हते। जाबालेरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृतः। पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरे प्रीतिमापन्ने प्रियन्ते सर्वदेवतः। पिता यस्य क्वचित् दृष्टो न तस्य कश्चिद् गतिः। जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः। पृथैव तस्य सर्वाणि कर्माण्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुत्तापः पितुस्तीव्रं विषं दहति यं सुताम्। जपादिविफलं तत्र दग्धश्रित् युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननो मतोऽप्येवं कुर्वन्नेवावसेदते। यत्नात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टावपितरं सताम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय
शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादे यस्य दर्शनं महागुरुश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधस्तैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौते पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीते करो नित्यं सर्वकर्माण्यथार्हति।